श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 12 सर्गः। सतां परिषदं कृत्स्नां समीक्ष्य समितिञ्जयः प्रचोदयामास तदा प्रहस्तं वाहिनीपतिम्। सेनापते यथा ते स्युः कृतविद्याश्चतुर्विधाः योधान् अधिकरक्षायां तथा व्यादेष्टुमर्हसि। सप्रहस्तः प्रणीतात्मा चिकीर्षन् राजशासनम् विनिक्षिपद्बलं सर्वं बहिरन्तश्च मन्दिरे। ततो विनिक्षिप्य बलं पृथङ्नगरगुप्तये प्रहस्तः प्रमुखे राज्ञः निशसादजगाद च। निहितं बहिरन्तश्च बलं बलवतस्तव कुरुष्वाविमनाः क्षिप्रं यदभिप्रेतमस्तु ते। प्रहस्तस्य वचः श्रुत्वा राजा राज्यहिते रतः सुखेप्सुः सुहृदां मध्ये व्याजहारस रावणः। प्रियाप्रिये सुखं दुःखं लाभालाभौ हिताहिते धर्मकामार्थकृच्छ्रेषु यूयमर्हथ वेदितुम्। सर्वकृत्यानि युष्माभिः समारब्धानि सर्वदा मन्त्रकर्मनियुक्तानि न जातु विफलानि मे। सोमग्रहनक्षत्रैः मरुद्भिरिव वासवः भवद्भिरहमत्यर्थं वृतः श्रियमवाप्नुयाम्। अहं तु खलु सर्वान्वः समर्थयितुमुद्यतः कुम्भकर्णस्य तु स्वप्नान्नेममर्थमचोदयम्। अयं हि सुप्तः षण्मासान् कुम्भकर्णो महाबलः सर्वशस्त्रभृतां मुख्यः स इदानीं समुत्थितः। इयं च दण्डकारण्यात् रामस्य महिषी प्रिया रक्षोभिश्चरिताद्देशात् आनीता जनकात्मजा। सामेन शय्यामारोढुम् इच्छत्यलसगामिनी त्रिषु लोकेषु चान्या मे न सीता सदृशी मता। तनुमध्या पृथुश्रोणी शारदेन्दुनिभानना हेमबिम्बनिभा सौम्या मायेव मयनिर्मिता। सुलोहिततलौ श्लक्ष्णौ चरणौ सुप्रतिष्ठितौ दृष्ट्वा ताम्रनखौ तस्याः दीप्यते मे शरीरजः। हुताग्नेरर्चिसङ्काशाम् येनां सौरीमिव प्रभाम् उन्नसं वदनं वल्गु विपुलं चारुलोचनम्। पश्यंस्तथा वशस्तस्याः
कामस्य वशमेयिवान् क्रोधहर्षसमानेन दुर्वर्णकरणेन च शोकसन्तापनित्येन कामेन कलुषीकृतः सा तु संवत्सरं कालं मामयाचत भामिनी प्रतीक्षमाणा भर्तारं रामम् आयतलोचना तन्मया चारुनेत्रायाः प्रतिज्ञातं वचः शुभम् श्रान्तोऽहं सततं कामात् यातो हय इवाध्वनि कथं सागरमक्षोभ्यम् उत्तरन्ति वनौकसः बहुसत्त्वझषाकीर्णं तौ वा दशरथात्मजौ अथवा कपिनैकेन कृतं नः कदनं महत् दुर्ज्ञेयाः कार्यगतयः ब्रूतयस्य यथा मतिः मानुषान्मे भयं नास्ति तथापि तु विमृश्यताम् तदा देवासुरे युद्धे युष्माभिः सहितो जयम् ते मे भवन्तश्च तथा सुग्रीवप्रमुखान् हरीन् परे पारे समुद्रस्य पुरस्कृत्य नृपात्मजौ सीतायाः पदवीं प्राप्तौ सम्प्राप्तौ वरुणालयम् अदेया च यथा सीता वध्यौ दशरथात्मजौ भवद्भिर्मन्त्र्यतां मन्त्रः सुनीतं चाभिधीयताम् न हि शक्तिं प्रपश्यामि जगत्यन्यस्य कस्यचित् सागरं वानरैः तीर्त्वा निश्चयेन जयो मम तस्य कामपरीतस्य निशम्य परिदेवितं कुम्भकर्णः प्रचुक्रोध वचनं चेदमब्रवीत् यदा तु रामस्य स लक्ष्मणस्य प्रसह्य सीता खलु साइहाहृता सकृत्समीक्ष्यैव सुनिश्चितं तदा भजेत चित्तं यमुनेव यामुनम् सर्वमेतन्महाराज कृतमप्रतिमं तव विधीयेत सहास्माभिः आदावेवास्य कर्मणः न्यायेन राजकार्याणि यः करोति दशानना न स सन्तप्यते पश्चात् निश्चितार्थमतिर्नृपः अनुपायेन कर्माणि विपरीतानि यानि च क्रियमाणानि दुष्यन्ति हवींष्यप्रयतेष्विव यः पश्चात्पूर्वकार्याणि कर्माण्यभिचिकीर्षति पूर्वं चापरकार्याणि न स वेद नयानयौ चपलस्य तु कृत्येषु प्रसमीक्ष्याधिकं बलं क्षिप्रमन्ये प्रपद्यन्ते
क्रौञ्चस्य खमिव द्विजाः त्वयेदं महदारब्धं कार्यम् अप्रतिचिन्तितं दिष्ट्या त्वां नावधीद्रामः विषमिश्रमिवामिषम् तस्मात् त्वया समारब्धं कर्म ह्यप्रतिमं परैः अहं समीकरिष्यामि हत्वा शत्रूंस्तवानघा अहमुत्सादयिष्यामि शत्रूंस्तव विशाम्पते यदि शक्रविवस्वन्तौ यदि पावकमारुतौ तावहं योधयिष्यामि कुबेरवरुणावपि गिरिमात्रशरीरस्य महापरिघयोधिनः नर्दतस्तीक्ष्णदंष्ट्रस्य बिभियाद्वै पुरन्दरः पुनर्मां सद्वितीयेन शरेण निहनिष्यति ततोऽहं तस्य पास्यामि रुधिरं काममाश्वसा वधेन वै दाशरथेः सुखावहं जयं तवाहर्तुमहं यतिष्ये हत्वा च रामं सह लक्ष्मणेन खादामि सर्वान् हर्यूथमुख्यान् रमस्व कामं पिब चाग्र्यवारुणीं कुरुष्व कार्याणि हितानि विज्वरः मया तु रामे गमितेयमक्षयम् चिराय सीता वशगा भविष्यति इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 12 सर्गः।